जगद्धात्री नमस्तुभ्यं विष्णोश्च प्रियवल्लभे यतो ब्रह्मादयो देवा सृष्टिस्थित्यन्धकारिणः नमस्तुलसी कल्याणी नमो विष्णुप्रिये शुभे नमो मोक्षप्रदे देवी नमः सम्पत्प्रदायिके तुलसी पातु मां नित्यं सर्वावत्योऽपि सर्वदा कीर्तितापि स्मृता वापि पवित्रयति मानवम् नमामि शिरसा देवीं तुलसीं विलसत्तनुं यां दृष्ट्वा पापिनो मर्त्य मुच्यन्ते सर्वकिल्पिषात् तुलस्या रक्षितं सर्वं दुजक्येदचराचरं या विनिर्हन्ति पापानि दृष्ट्वा पापिभिर्नरैः नमस्तुलस्यतितरां यस्यै दत्ता बलिः खलौ कलयन्ति सुखं सर्वं स्त्रियो वस्यास्तदा परे तुलस्या नापरं किञ्चित्